राजं ब्रह्मणां ब्रह्मणस्पद नः शृण्वन्नोतिभिस्वेदधनं मजो भवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरदस्तस्य बाधयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्वथा आपो जनयथा जनः ॐ तच्छंयो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अधो ज्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जक्रामतो सा जनानजने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वता वसन्तो अस्यासेदाज्यम् ग्रीष्म इध्मः शरद्धविः सप्तास्यादन्परिधरः त्रिसप्तसमिधः कृताः देवा यज्ञन्तन्वानाः अभद्रं पुरुषं पशुं तैयज्ञं परिजि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्जयश्चरे तस्माद् यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यं पशोगुष्टागश्चक्रे वारव्यान आरण्याङ्ग्राम्याश्चरे तस्माद् यज्ञात् सर्वहुतः कर्तः सामानिजज्ञिरे छन्दागुंसजज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयाततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधो कथिथा व्यकल्पयन् मुखं किमस्य गो बाहो कावो रूपादावुच्यते ब्राह्मणस्य मुखमादेत् बाहोराजन्यः कृतः उतरस्य यद्वैश्यः पद्भ्यागं शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसेदन्तरिक्षौ शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् नस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदनु यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्
ते हनागं हेमानः सदन्ते यत्र पूर्वे साध्याः सन्ति अभ्यः सम्भोध पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधे तस्य त्वष्टा विदधद्रूपवेदे तत्पुरुषस्य विश्वमाजानमग्रे वेदाः वेदं पुरुषं महान्तौ आदित्यवर्णं तमधः परस्तात् तमेवं विद्वानमृत भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधतः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाद ब्राह्मणे ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् अस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपौ अश्विनौ व्यात्तौ अमुं मनिषाण सर्वं मनिषाण तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदने देवी स्वस्तिरस्तु नः तस्तर्वानुजेभ्यः ऊर्ध्वन्ति गातुभेददौ षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 यस्ते मन्यो विधद्वत्रसायकतः ओदः पुष्यति मानशको साह्यामदाचमार्ज्यन्त्वजा सहस्कृतेन सहसा सहस्पदा मञ्जुरेन्द्रो मञ्जुरेवासा देवो मञ्जुर्होत वरुणो जातवेदाः मञ्जुं विशाएन देवानो शैर्या पाहिनो मञ्जो तपसा ददोषाः अभेः मञ्जो तपदस्तवीयान्तपासा रुजा विजहिशत्रूनो अमित्रः वृत्रः दस्युः च विश्वावधोऽन्याभारात्पन्नः संहिमन्यो अभिभूत्योजास्वरम्भो अभिमादशाहः विश्वदर्शनिः सहोरिः सह वारस्मास्वादप्रदानादुधेः भागः सन्नपरेतोऽस्मितवक्त्रत्वा तन्तामन्यो क्रतुज्जहेराहं स्वातनोर्बलदयाजमेः अनन्ते अस्मि भवेः कर्वां प्रातिजेन सहोरे विश्वधायः मन्यो वज्रन्नभिमामापवृत्स्माना वदस्यो नृतपोऽध्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्रादिजङ्घना बभूरि धोमिते धर्णं मध्वा अग्रमभा उपांशु प्रथमापि भावा विरामन्यो सरथामार्जन्तो हर्षामानासो दुषितामाहुत्वः संशिजाना अभिप्रयन्तदरो अग्निरूपाः अग्निरिव मन्योत्विषतः सहस्पतेनानेर्नः सहुरे होतजेधि शत्रून् विभजस्व वेद ओजोमिमानो विमृधोऽनुदस्म सहस्रमन्यो अभिमातमस्मे रुजं मृणं प्रामृणं प्रेहि शत्रूनो उग्रन्ते बाजो आनन्दारो रुद्रे वजे वदन्नेद एकजत्तौ एको बहो नाम जमन्यवेडितो विशौ विशञ्जुधरे अकृत्वरुत्वजा विजन्तमन्तं घोषं विजयाया गृह्महे विजयजगृदिन्द्र इवानवप्रभो अस्माकं मन्यो अभवेह प्रियन्ते नाम सौर्य गणे मद विद्मातमुत्संयत आबभूथ आभूत्यातः तावत्रदारकतो बिभर्ष विभूत उत्तारम् कर्ताणो मन्यो सामेध्येति महाधनस्य
संतृष्टन्धनामभजौ समाकृतभस्मभ्यो दत्तां वरुणश्च मन्युः हृदाय च तत्र भप्पराय दासो अपनिल धन्वना गाधन्वना जिञ्जरेम धन्वना देव्राः समदोदरेम तनुशत्रोरपकामं कृणोति धन्वना वा प्रदिशोदरेम शान्ता पृथिवी शिवमन्तरिक्षन्त्योर्नो यभयन्नोऽस्तु शिवादिश प्रतिश उद्दिशो न आपो विश्वतः परिभान्ति शान्तिः आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् ॐ इष्टं दत्त्वारिष्टं भञ्जन भञ्जन स्वाहा सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधे तमस्तु मा विद्विषावहै शान्तिः अन्तरिक्षं पादः यौः पादः तिजः पादः परोरजाः पादः विराज्येव प्रतिष्ठति ॐ श्रीकृष्णायां दशम्यां बन्धवादहे पूर्वाभाद्रा प्रभूताय मङ्गलं श्रीहनुमते मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं पादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि।